शरणमहं प्रपद्ये सुतरसितरसे नमः ॐ भीं दुर्गायै नमः धामुद्दिवरणां रूपं देहि यशश्च सततं पश्यं जगत्यावृतम् वशीकरणकार्यार्थं पुरा देवेन निर्मितं यथा राजा महाज्ञानं वस्त्रं धान्यं महावसु वाक्यं ददाति वाराहि यथा त्वं वशमानया अन्तर्बहिश्च मनसि व्यापारेषु सभाषु च यथा मामेवं स्मरति तथा वश्यं वशं कुरु चामरं दोलिकां छत्रं राजचिह्नानि यच्छति अभीष्टं सम्प्रदो राज्यं यथा देवि वशं कुरु मन्मथस्मरणाद्राम रतिर्जातु महासः स्त्रीरत्नेषु महत्प्रेम तथा जनय कामदे मृगपक्ष्यादयाः सर्वे मां दृष्ट्वा प्रेममोहिताः अनुगच्छति मामेव तत्पदाराधयां कुरु तत्पदायां वश्यस्त्वस्तोत्रमिदं देव्य त्रिसन्ध्यं यः पठेन्नरः अभीष्टं प्राप्नुयात् भक्तो रमां राज्यं यथापि इति अथर्वशीर्षिकायां वश्यवाराही स्तोत्र